श्रीगणेश अष्टोत्तरशतनामस्तोत्रम्। श्रीशिव उवाच। काश्यां तु बहवो विघ्नाः काशीवासवियोजकाः। तच्छान्त्यर्थं ढुण्ढिराजः पूजनीयः प्रयत्नतः। अष्टोत्तरशतं दिव्यैर्गणेशस्यैव नामभिः कर्तव्यमतियत्नेन नवदुर्वाङ्कुरार्पणम्। हिरण्मयतनुं शुद्धं सर्वार्तिहरमव्ययम्। वरदं गणपं ध्यात्वा पूजाकार्या प्रयत्नतः। ऋषिर्विघ्नेश इत्यादि नाम्नां सर्वेश्वरः शिवः। देवता विघ्नराजोऽत्र छन्दोऽनुष्टुप् शुभप्रदम्। सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका। कीलकं गणनाथस्य पूजाकार्येति कामदा। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः। विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः। समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्यकामदः कान्तिदः कविः। कामरूपी कामवेशो कमलाक्षः कलाधरः। सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः। दीर्घतुण्डघनुः श्रीमानन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः। योगीशो योगवन्द्याङ्घ्रिरुमाजनुरयापहः। एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः। सिद्धिदः करुणासिन्धु भगवान् भव्यविग्रहः। विकटः कपिलो ढुण्ढिरुग्रो भीमोदरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिःस्वरूपो भूतात्मा धूमकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षो बालदुर्वाङ्कुरप्रियः। भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनासीनो मणिकुण्डलमण्डितः। भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः। पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकम्। सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते। एकैकमेव तन्नाम दिव्यं जत्वा मुनीश्वराः। प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः। दूर्वायुग्मानि सङ्गृह्य नूतनान्यतियत्नतः। पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया। नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकम्। वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः। वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकम्। ध्यायेदघहरं शुद्धकाञ्चनाभमनामयम्। ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः। पूजाकार्याविशेषेण नामोच्चारणपूर्वकम्। ततश्च मोदकैः दिव्यैः सुगन्धिघृतपाचितैः। नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम्। अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः। तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः। प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया। कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः। ततः सन्तर्प्यविधिक्षैवान् ब्राह्मणसम्भावान्। पुनरभ्यर्च्य विघ्नेशमिमं मन्त्रमुदीरयेत्। वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ। निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे। इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा। नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकम्।
ढुण्ढिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परम्। देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चासुचिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे च रणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत् स्नानशौचादिकं नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च असक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं संशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण हन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षोत्तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातुं पाञ्चकरद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावूरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं
त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यामभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचमृद्धिर्सिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकम् सर्ववर्मसु देवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नार्योनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मनमथः प्रभुः क्षेत्रपः पिसितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणकाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशश्चिन्तितप्रदः लमणस्य गणाध्यक्षो मृत्तिकागणनायकः ताण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णु शिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परम् स्मरणाद् भूपतित्वं च लभते शाङ्गतां ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणम् प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकम् सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकम्
सुदारसुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जले अथवा नले रण्डे सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे चारणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवम् सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वतीपुत्ररूपम् पठति परमभोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात् इति परमरहस्यं देवदेवार्चितस्य कवचमुदितमेतत् पार्वतीसेन देव्यै पठति स लभ्यते वै भक्तितो भक्तवर्यः प्रचुर सकलसौख्यं शक्तिपुत्रप्रसादात् प्रचुर सकलसौख्यं शक्तिपुत्रप्रसादात्। श्रीरुद्रयामलतन्त्रे उमामहेश्वरसंवादे श्रीमदुच्छिष्टगणेशकवचं समाप्तम्। श्रीगणेशस्तवराजस्तोत्रम्। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदम् न न्यासो न च संस्कारो न होमो न च तर्पणम् न मार्जनं च 50 जपमात्रतः सिद्ध्यत्यर्चनतः 5 ब्राह्मणभोजनात्। अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप् छन्दः। श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पितं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरेष सूनुरीश्वर स्त्वम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम् गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोङ्ग थोङ्ग थय्य थय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते सदा नमामि नायकैकनायकं विनायकम्।
कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारको स्तुतारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। श्रीगणेशाष्टोत्तरशतनामस्तोत्रम् श्रीशिव उवाच काश्यां तु बहवो विघ्नाः काशीवासवियोजकाः तच्छान्त्यर्थं ढुण्ढिराजः पूजनीयः प्रयत्नतः अष्टोत्तरशतं दिव्यैर्गणेशस्यैव नामभिः कर्तव्यमतियत्नेन नवदुर्वाङ्कुरार्पणम् हिरण्मयतनुं शुद्धं सर्वार्तिहरमव्ययं वरदं गणपं ध्यात्वा पूजाकार्या प्रयत्नतः ऋषिर्विघ्नेश इत्यादि नाम्नां सर्वेश्वरः शिवः देवता विघ्नराजोऽत्र छन्दोऽनुष्टुप् शुभप्रदं सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका कीलकं गणनाथस्य पूजाकार्येति कामदा ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्यकामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमानन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रिरुमाजनुरयापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धु भगवान् भव्यविग्रहः विकटः कपिलो ढुण्ढिरुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदुर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः
पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकम्। सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते। एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः। प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः। दूर्वायुग्मानि सङ्गृह्य नूतनान्यति यत्नतः। पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया। नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकम्। वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः। वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकम्। ध्यायेदघहरं शुद्धकाञ्चनाभमनामयम्। ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः। पूजाकार्याविशेषेण नामोच्चारणपूर्वकम्। ततश्च मोदकैः दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम्। अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः। प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः। ततः सन्तर्प्यविधिक्षैवान् ब्राह्मणसम्भावान्। पुनरभ्यर्च्य विघ्नेशमिमं मन्त्रमुदीरयेत्। वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ। निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे। इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकम्। ढुण्ढिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकम्। तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परम्। देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक। विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चासु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गुह्याद्गुह्यतरं महत्। उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम्। अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम्। एकान्ते निर्जनेरण्ये गह्वरे च रणाङ्गणे। सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले। सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत्। स्नानशौचादिकं नास्ति निर्बन्धनं प्रिये। दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये। सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति। निन्दकाय कुशिष्याय खलाय कुटिलाय च। दुष्टाय परशिष्याय घातकाय शठाय च। वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च। असक्ताय च क्रूराय गुरुद्रोहरताय च। न दातव्यं न दातव्यं न दातव्यं कदाचन। गुरुभक्ताय दातव्यं संशिष्याय विशेषतः। तेषां सिद्ध्यन्ति शीघ्रेण ह्यन्यथा न च सिद्ध्यति। गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम्। देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः। आकाशे च फलं प्राप्तं नान्यथा वचनं मम। एषा राजवती विद्या विना पुण्यं न लभ्यते। अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकम्। येन विज्ञातमात्रेण राजभोगफलप्रदम्। ऋषिर्मे गणकः पातु शिरसि च निरन्तरम्। त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे। हृदये पातु मां नित्यमुच्छिष्टगणदेवता। गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः।
कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम् हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षोत्तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातुं पाञ्चकरद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावूरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथा कासे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतम् त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यामभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचमृद्धिर्सिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकम् सर्ववर्मसु देवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नार्योनिरशाश्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मनमथः प्रभुः क्षेत्रपः पिसितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणकाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लमणस्य गणाध्यक्षो मृत्तिकागणनायकः ताण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदैवतः
नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परम् स्मरणाद् भूपतित्वं च लभते शाङ्गतां ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणम् प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकम् सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकम् सुदारसुप्रजा सौख्यं सर्वसिद्धिकरं नृणाम् जले अथवा नले रण्डे सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवम् सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सतिमोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वती पुत्ररूपम् पठति परमभोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात् इति परमरहस्यं देवदेवार्चितस्य कवचमुदितमेतत् पार्वतीसेन देव्यै पठति स लभ्यते वै भक्तितो भक्तवर्यः प्रचुर सकलसौख्यं शक्तिपुत्रप्रसादात् प्रचुर सकलसौख्यं शक्तिपुत्रप्रसादात्। श्रीरुद्रयामलतन्त्रे उमामहेश्वरसंवादे श्रीमदुच्छिष्टगणेशकवचं समाप्तम्। श्रीगणेशस्तवराजस्तोत्रम्। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदम्। न न्यासो न च संस्कारो न होमो न च तर्पणम् न मार्जनं च 50 सहस्रजपमात्रतः सिद्ध्यत्यर्चनतः 500 ब्राह्मणभोजनात्। अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप्छन्दः। श्रीमहागणपतिर्देवता। श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पितं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं
न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम् गणाधिपत्वमष्टमूर्तिरेष सूनुरीश्वर स्त्वम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम् गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमित्तथोङ्गथोङ्गथय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पनानिदानमादिरूपसम् गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारको स्तुतारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकम् शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। श्रीगणेश अष्टोत्तरशतनामस्तोत्रम् श्रीशिव उवाच काश्यां तु बहवो विघ्नाः काशीवासवियोजकाः तच्छान्त्यर्थं ढुण्ढिराजः पूजनीयः प्रयत्नतः अष्टोत्तरशतं दिव्यैर्गणेशस्यैव नामभिः कर्तव्यमतियत्नेन नवदुर्वाङ्कुरार्पणं हिरण्मयतनुं शुद्धं सर्वार्तिहरमव्ययं वरदं गणपं ध्यात्वा पूजाकार्या प्रयत्नतः ऋषिर्विघ्नेश इत्यादि नाम्नां सर्वेश्वरः शिवः देवता विघ्नराजोऽत्र छन्दोऽनुष्टुप् शुभप्रदं सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका कीलकं गणनाथस्य पूजाकार्येति कामदा ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिर्रमेयात्मा विश्वाधारः सनातनः
सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्यकामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमानन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रिरुमाजनुरयापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धु भगवान् भव्यविग्रहः विकटः कपिलो ढुण्ढिरुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदुर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकम् सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः दूर्वायुग्मानि संगृह्य नूतनान्यतियत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे सकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेदघहरं शुद्धकाञ्चनाभमनामयं ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकै दिव्यै सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्पविधिक्षैवान् ब्राह्मणसम्भावान् पुनरभ्यर्च्य विघ्नेशमिमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चा विशेषेण पूजां कृत्वा ततः परम् देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चासुचिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे च रणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत्
स्नानशौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं संशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण हन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलकसर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षोत्तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातुं पाञ्चकरद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावूरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यामभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचमृद्धिर्सिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकम् सर्ववर्मसु देवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु पातु मां च धनेश्वरः गदाधरः सदा पातु पातु मां काममोहितः
नग्ननारीरतः पातु पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नारियोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु पातु मां भगवल्लभः जटाधरः सदा पातु पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मनमथ प्रभुः क्षेत्रपः पिसितं पातु पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणकाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशश्चिन्तितप्रदः लमणस्य गणाध्यक्षो मृत्तिकागणनायकः ताण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनम् राजद्वारस्थितं पातु पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परम् स्मरणाद् भूपतित्वं च लभते शाङ्गतां ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणम् प्रातर्मध्याह्नः सायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकम् सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकम् सुदारसुप्रजा सौख्यं सर्वसिद्धिकरं नृणाम् जले अथवा नले रण्डे सिन्धुतीरे सरित्तटे अश्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवम् सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सतिमोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वती पुत्ररूपम् पठति परमभोगैश्वर्यमोक्षप्रदं च
लभति सकलसौख्यं शक्तिपुत्रप्रसादात् इति परमरहस्यं देवदेवार्चितस्य कवचमुदितमेतत् पार्वतीसेन देव्यै पठति स लभ्यते वै भक्तितो भक्तवर्यः प्रचुर सकलसौख्यं शक्तिपुत्रप्रसादात् प्रचुर सकलसौख्यं शक्तिपुत्रप्रसादात्। श्रीरुद्रयामलतन्त्रे उमामहेश्वरसंवादे श्रीमदुच्छिष्टगणेशकवचं समाप्तम्। श्रीगणेशस्तवराजस्तोत्रम्। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदम्। न न्यासो न च संस्कारो न होमो न च तर्पणम् न मार्जनं च 50 जपमात्रतः सिद्ध्यत्यर्चनतः 5 ब्राह्मणभोजनात्। अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप् श्रीमहागणपतिर्देवता। श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पितं प्रमोदकैः प्रमोदमोदकं यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरेष सूनुरीश्वर स्त्वम्बरं च संबरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम् गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोङ्गथोङ्ग थय्य थय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारको स्तुतारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः
यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। श्रीगणेश अष्टोत्तरशतनामस्तोत्रम्। श्रीशिव उवाच काश्यां तु बहवो विघ्नाः काशीवासवियोजकाः तच्छान्त्यर्थं ढुण्ढिराजः पूजनीयः प्रयत्नतः अष्टोत्तरशतं दिव्यैर्गणेशस्यैव नामभिः कर्तव्यमतियत्नेन नवदूर्वाङ्कुरार्पणम् हिरण्मयतनुं शुद्धं सर्वार्तिहरमव्ययं वरदं गणपं ध्यात्वा पूजाकार्या प्रयत्नतः ऋषिर्विघ्नेश इत्यादीनाम्नां सर्वेश्वरः शिवः देवता विघ्नराजोऽत्र छन्दोऽनुष्टुप् शुभप्रदं सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका कीलकं गणनाथस्य पूजाकार्येति कामदा। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्यकामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमानन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रिरुमाजनुरयापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धु भगवान् भव्यविग्रहः विकटः कपिलो ढुण्ढिरुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदुर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकम् सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः दूर्वायुग्मानि सङ्गृह्य नूतनान्यति यत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे सकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेदघहरं शुद्धकाञ्चनाभमनामयं ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकैः दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः
तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्प्यविधिक्षैवान् ब्राह्मणसम्भावान् पुनरभ्यर्च्य विघ्नेशमिमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चा विशेषेण पूजां कृत्वा ततः परम्। देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चासु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे च रणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत् स्नानशौचादिकं नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च असक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं संशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण हन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षोत्तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातुं पाञ्चकरद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावूरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः
आपादमस्तकान्तं च उमापुत्रश्च पातु माम् दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतम् त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यामभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचमृद्धिर्सिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकम् सर्ववर्मसु देवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नार्योनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मनमथः प्रभुः क्षेत्रपः पिसितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणकाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशश्चिन्तितप्रदः लमणस्य गणाध्यक्षो मृत्तिकागणनायकः ताण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनम् राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम्
उच्छिष्टगणनाथस्य समन्त्रं कवचं परम् स्मरणाद् भूपतित्वं च लभते शाङ्गतां ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणम् प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकम् सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकम् सुदारसुप्रजासौख्यं सर्वसिद्धिकरं नृणाम् जले अथवा नले रण्ये सिन्धुतीरे सरित्तटे अश्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवम् सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वती पुत्ररूपम् पठति परमभोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात् इति परमरहस्यं देवदेवार्चितस्य कवचमुदितमेतत् पार्वतीसेन देव्यै पठति स लभ्यते वै भक्तितो भक्तवर्यः प्रचुरसकलसौख्यं शक्तिपुत्रप्रसादात् प्रचुरसकलसौख्यं शक्तिपुत्रप्रसादात्। श्रीरुद्रयामलतन्त्रे उमामहेश्वरसंवादे श्रीमदुच्छिष्टगणेशकवचं समाप्तम्। श्रीगणेशस्तवराजस्तोत्रम्। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदम् न न्यासो न च संस्कारो न होमो न च तर्पणम् न मार्जनं च 50 जपमात्रतः सिद्ध्यत्यर्चनतः 5 ब्राह्मणभोजनात्। अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप्छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समर्चना समर्पितं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरेष सूनुरीश्वर स्त्वम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम् गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरम् महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकम्
सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमिद्धिमित्तथोङ्गथोङ्गथय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकं शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः। श्रीगणेशाष्टोत्तरशतनामस्तोत्रम्। श्रीशिव उवाच काश्यां तु बहवो विघ्नाः काशीवासवियोजकाः तच्छान्त्यर्थं ढुण्ढिराजः पूजनीयः प्रयत्नतः अष्टोत्तरशतं दिव्यैर्गणेशस्यैव नामभिः कर्तव्यमतियत्नेन नवदुर्वाङ्कुरार्पणं हिरण्मयतनुं शुद्धं सर्वार्तिहरमव्ययं वरदं गणपं ध्यात्वा पूजाकार्या प्रयत्नतः ऋषिर्विघ्नेश इत्यादि नाम्नां सर्वेश्वरः शिवः देवता विघ्नराजोऽत्र छन्दोऽनुष्टुप् शुभप्रदं सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका कीलकं गणनाथस्य पूजाकार्येति कामदा। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्यकामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमानन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रिरुमाजनुरयापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धु भगवान् भव्यविग्रहः विकटः कपिलो ढुण्ढिरुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदुर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः
लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकम् सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः दूर्वायुग्मानि सङ्गृह्य नूतनान्यतियत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेदघहरं शुद्धकाञ्चनाभमनामयम् ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकै दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्पविधिक्षैवान् ब्राह्मणसम्भावान् पुनरभ्यर्च्य विघ्नेशमिमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्ढिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चा विशेषेण पूजां कृत्वा ततः परम् देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चासु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे च रणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत् स्नानशौचादिकं नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च असक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं संशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण हन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम
एषा राजवती विद्या विना पुण्यं न लभ्यते। अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम्। ऋषिर्मे गणकः पातु शिरसि च निरन्तरम्। त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे। हृदये पातु मां नित्यमुच्छिष्टगणदेवता। गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः। कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा। पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः। शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम्। हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके। उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने। पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु। भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः। तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके। गम्बीजं च तथा रक्षोत्तथा त्वग्रे च पृष्ठके। सर्वकामश्च हृत्पातु पातुं पाञ्चकरद्वये। उच्छिष्टाय च हृदये वह्निबीजं तथोदरे। मायाबीजं तथा कट्यां द्वावूरु सिद्धिदायकः। जङ्घायां गणनाथश्च पादौ पातु विनायकः। शिरसः पादपर्यन्तमुच्छिष्टगणनायकः। आपादमस्तकान्तं च उमापुत्रश्च पातु माम्। दिशोष्टौ च तथा काशे पाताले विदिशाष्टके। अहर्निशं च मां पातु मदचञ्चललोचनः। जले नले च संग्रामे दुष्टकारागृहे वने। राजद्वारे घोरपथे पातु मां गणनायकः। इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतम्। त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः। बाह्यामभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः। सर्वसिद्धिप्रदं देवी कवचमृद्धिर्सिद्धिदम्। एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम्। इदं रहस्यं कवचमुच्छिष्टगणनायकम्। सर्ववर्मसु देवेशि इदं कवचनायकम्। एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते। धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां। शिवपुत्रः सदा पातु मां सुरार्चितः। गजाननः सदा पातु गणराजश्च पातु मां। सदा शक्तिरतः पातु मां कामविह्वलः। सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः। पञ्चमोदकरः पातु मां पार्वतीसुतः। पाशाङ्कुशधरः पातु मां च धनेश्वरः। गदाधरः सदा पातु मां काममोहितः। नग्ननारीरतः पातु मां च गणेश्वरः। अक्षयं वरदः पातु शक्तियुक्तिः सदावतु। भालचन्द्रः सदा पातु नानारत्नविभूषितः। उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः। नारीयोनिरसास्वादः पातु मां गजकर्णकः। प्रसन्नवदनः पातु मां भगवल्लभः। जटाधरः सदा पातु मां च किरीटिकः। पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां। नग्नसाममदोन्मत्तः पातु मां गणदैवतः। वामाङ्गे सुन्दरीयुक्तः पातु मां मनमथः प्रभुः। क्षेत्रपः पिसितं पातु मां श्रुतिपाठकः। भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः। स्मिताननः सदा पातु श्रीगणेशकुलान्वितः। श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः। श्वेतार्कगणनाथश्च हरिद्रागणनायकः।
पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणकाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लमणस्य गणाध्यक्षो मृत्तिकागणनायकः ताण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनम् राजद्वारस्थितं पातु पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परम् स्मरणाद् भूपतित्वं च लभते शाङ्गतां ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणम् प्रातर्मध्याह्नः सायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकम् सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकम् सुदारसुप्रजा सौख्यं सर्वसिद्धिकरं नृणाम् जले अथवा नले रण्डे सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवम् सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सतिमोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वती पुत्ररूपम् पठति परमभोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात् इति परमरहस्यं देवदेवार्चितस्य कवचमुदितमेतत् पार्वतीसेन देव्यै पठति स लभ्यते वै भक्तितो भक्तवर्यः प्रचुर सकलसौख्यं शक्तिपुत्रप्रसादात् प्रचुर सकलसौख्यं शक्तिपुत्रप्रसादात्। श्रीरुद्रयामलतन्त्रे उमामहेश्वरसंवादे श्रीमदुच्छिष्टगणेशकवचं समाप्तम्। श्रीगणेशस्तवराजस्तोत्रम्। श्रीगणेशाय नमः। श्रीभगवानुवाच गणेशस्य स्तवं वक्ष्ये कलौ झटिति सिद्धिदम् न न्यासो न च संस्कारो न होमो न च तर्पणम् न मार्जनं च 50 सहस्रजपमात्रतः सिद्ध्यत्यर्चनतः 5 सद्ब्राह्मणभोजनात्
अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप् छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः विनायकैकभावना समर्चना समर्पितं प्रमोदकैः प्रमोदकं यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डमण्डनं कृतं सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियं सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम् गणाधिपत्वमष्टमूर्तिरेष सूनुरेश्वर स्त्वम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम् गजाननं नमो गजाननामृताब्धिचन्दिरं समस्तवेदवादसत्कलाकलापमन्दिरम् महान्तराय कृत्तमोर्कमाश्रितोन्दरूपकं सरत्नहेमघण्टिकानिनादनूपुरस्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोङ्गथोङ्ग थय्य थय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यते सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पनानिदानमादिरूपसं गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदं भजे प्रचण्डतुन्दिलं सदन्दसूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितं सुरासुरौघयोः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारको स्तुतारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः भवार्णवस्थघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरोः स्तोत्रं गणेशाष्टकम् शुद्धः संयतचेतसा यदि पठे नित्यं त्रिसन्ध्यं पुमान् तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथाः।